ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. చాప్టర్ నంబర్ 5, పంచమోధ్యాయः in Durga Saptashati, shloka number 81 till shloka number 129, which is the end of chapter number 5. स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी करोतु सा नः शुभहेतुरीश्वरी करोतु सा नः शुभहेतुरीश्वरी करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापितैर् या साम्प्रतं चोद्धतदैत्यतापितैर् या साम्प्रतं चोद्धतदैत्यतापितैर् या साम्प्रतं चोद्धतदैत्यतापितैर् अस्माभिरीशा च सुरैर्नमस्यते अस्माभिरीशा च सुरैर्नमस्यते अस्माभिरीशा च सुरैर्नमस्यते अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः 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 सर्वापदो भक्तिविनम्रमूर्तिभिः सर्वापदो भक्तिविनम्रमूर्तिभिः सर्वापदो भक्तिविनम्रमूर्तिभिः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच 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 एवं स्तवाभियुक्तानाम् एवं स्तवाभियुक्तानाम् एवं स्तवाभियुक्तानाम् एवं स्तवाभियुक्तानाम् देवानां तत्र पार्वती देवानां तत्र पार्वती देवानां तत्र पार्वती देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये स्नातुमभ्याययौ तो ये स्नातुमभ्याययौ तो ये स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन जाह्नव्या नृपनन्दन जाह्नव्या नृपनन्दन जाह्नव्या नृपनन्दन साब्रवीथान् सुरान् शुभ्रूर् साब्रवीतान् सुरान् शुभ्रूर् साब्रवीतान् सुरान् शुभ्रूर् साब्रवीतान् सुरान् शुभ्रूर् भवद्भिस्तूयतेऽत्र का भवद्भिस्तूयतेऽत्र का भवद्भिस्तूयतेऽत्र का भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या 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 शरीरकोशतश्चास्यास्. So if you are finding difficulty in this word, you can read it as sharirакоша tashchasyas tash tash, that sound tash tash chasyas.
So sharirakoshatashchasyas. It can go like that. Okay, Guruji. Samudbhuta bravit shiva. समुद्भूता ब्रवीत् शिवा शरीरकोशतश्चास्या समुद्भूता ब्रवीत् शिवा. Correct, Guruji? Bravit shiva. ब्रवीत् शिवा. Yeah. So the visarga followed by the sa. So chasyaha plus samud becomes taschasyas. The is sound gets added instead of the visarga. So sharirakosha taschasyas samudbhuta bravit shiva. शरीरकोशतश्चास्यास् समुद्भूता ब्रवीत् शिवा शरीरकोशतश्चास्यास् समुद्भूता ब्रवीत् शिवा शरीरकोशतश्चास्यास् समुद्भूता ब्रवीत् शिवा. स्तोत्रं ममैतत् क्रियते. स्तोत्रं ममैतत् क्रियते स्तोत्रं ममैतत् क्रियते स्तोत्रं ममैतत् क्रियते. शुम्भदैत्यनिराकृतैः. शुम्भदैत्यनिराकृतैः शुम्भदैत्यनिराकृतैः शुम्भदैत्यनिराकृतैः. देवैः समेतैः समरे. देवैः समेतैः समरे देवैः समेतैः समरे देवैः Sorry. देवैः समेतैः समरे निशुम्भेन पराजितैः. निशुम्भेन पराजितैः निशुम्भेन पराजितैः निशुम्भेन पराजितैः. शरीरकोशाद्यत्तस्याः. शरीरकोशाद्यत्तस्याः शरीरकोशाद्यत्तस्याः शरीरकोशाद्यत्तस्याः. पार्वत्या निःसृताम्बिका. पार्वत्या निःसृताम्बिका पार्वत्या निःसृताम्बिका पार्वत्या निःसृताम्बिका. कौशिकीति समस्तेषु. कौशिकीति समस्तेषु कौशिकीति समस्तेषु कौशिकीति समस्तेषु. ततो लोकेषु गीयते. ततो लोकेषु गीयते ततो लोकेषु गीयते ततो लोकेषु गीयते. तस्यां विनिर्गतायां तु. तस्यां विनिर्गतायां तु तस्यां विनिर्गतायां तु तस्यां विनिर्गतायां तु. कृष्णाभूत्सापि पार्वती. कृष्णा भूत्सापि पार्वती कृष्णा भूत्सापि पार्वती कृष्णा भूत्सापि पार्वती. काळीकेति समाख्याता. कालिकेति समाख्याता कालिकेति समाख्याता कालिकेति समाख्याता. हिमाचलकृताश्रया. हिमाचलकृताश्रया हिमाचलकृताश्रया हिमाचलकृताश्रया. ततोऽम्बिकां परं रूपम्. ततोऽम्बिकां परं रूपं ततोऽम्बिकां परं रूपं ततोऽम्बिकां परं रूपं. बिभ्राणां सुमनोहरम्. बिभ्राणां सुमनोहरं बिभ्राणां सुमनोहरं बिभ्राणां सुमनोहरम्. दधर्ष चण्डो मुण्डश्च. ददर्श चण्डो मुण्डश्च ददर्श चण्डो मुण्डश्च ददर्श चण्डो मुण्डश्च. भृत्यौ शुम्भनिशुम्भयोः. भृत्यौ शुम्भनिशुम्भयोः भृत्यौ शुम्भनिशुम्भयोः भृत्यौ शुम्भनिशुम्भयोः. ताभ्यां शुम्भाय चाख्याता. ताभ्यां शुम्भाय चाख्याता ताभ्यां शुम्भाय चाख्याता
ताभ्यां शुम्भाय चाख्याता तातीव सुमनोहरा सातीव सुमनोहरा सातीव सुमनोहरा सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज काप्यास्ते स्त्री महाराज काप्यास्ते स्त्री महाराज काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलम् भासयन्ती हिमाचलम् भासयन्ती हिमाचलम् भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपम् नैव तादृक्वचिद्रूपं नैव तादृक्वचिद्रूपं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम् दृष्टं केनचिदुत्तमं दृष्टं केनचिदुत्तमं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी ज्ञायतां काप्यसौ देवी ज्ञायतां काप्यसौ देवी ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर गृह्यतां चासुरेश्वर गृह्यतां चासुरेश्वर गृह्यतां चासुरेश्वर स्त्रीरत्नमतिचार्वङ्गी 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 द्योतयन्ती द्योतयन्ती दिशस्त्विषा द्योतयन्ती दिशस्त्विषा द्योतयन्ती दिशस्त्विषा द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र सा तु तिष्ठति दैत्येन्द्र सा तु तिष्ठति दैत्येन्द्र सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति तां भवान् द्रष्टुमर्हति तां भवान् द्रष्टुमर्हति तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो यानि रत्नानि मणयो यानि रत्नानि मणयो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो गजाश्वादीनि वै प्रभो गजाश्वादीनि वै प्रभो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि त्रैलोक्ये तु समस्तानि त्रैलोक्ये तु समस्तानि त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे साम्प्रतं भान्ति ते गृहे साम्प्रतं भान्ति ते गृहे साम्प्रतं भान्ति ते गृहे ऐरावतसमानीतो ऐरावतः समानीतो ऐरावतः समानीतो ऐरावतः समानीतो गजरत्नं पुरन्दरात् गजरत्नं पुरन्दरात् गजरत्नं पुरन्दरात् गजरत्नं पुरन्दरात् पारिजाततरुश्चायं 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 तथैवोच्छैश्रवाहयः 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 विमानं हंससंयुक्त विमानं हंससंयुक्त विमानं हंससंयुक्त विमानं हंससंयुक्त Okay, I made a mistake. It should be vimanam hamsa samyuktam विमानं हंससंयुक्तं विमानं हंससंयुक्तं विमानं हंससंयुक्तं
एतत् तिष्ठति तेऽङ्घणे एतत् तिष्ठति तेऽङ्गणे एतत् तिष्ठति तेऽङ्गणे एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् रत्नभूतमिहानीतं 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 यदासीद्वेदसोद्भूतम् यदासीद्वेधसोद्भुतं यदासीद्वेधसोद्भुतं यदासीद्वेधसोद्भुतम् निधिरेष महापद्मस् निधिरेष महापद्मस् निधिरेष महापद्मस् निधिरेष महापद्मस् समानीतो धनेश्वरात् समानीतो धनेश्वरात् समानीतो धनेश्वरात् समानीतो धनेश्वरात् इञ्जल्किनीं दधौ चाब्धिर् किञ्जल्किनीं ददौ चाब्धिर् किञ्जल्किनीं ददौ चाब्धिर् किञ्जल्किनीं ददौ चाब्धिर् मालामम्लानपङ्कजाम् मालामम्लानपङ्कजां मालामम्लानपङ्कजां मालामम्लानपङ्कजाम् छत्रन्ते वारुणङ्गेः छत्रं ते वारुणं गेहे छत्रं ते वारुणं गेहे छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति काञ्चनस्रावितिष्ठति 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 तथायं स्यन्दनवरो तथायं स्यन्दनवरो तथायं स्यन्दनवरो तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः यः पुरासीत् प्रजापतेः यः पुरासीत् प्रजापतेः यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिधानाम मृत्योरुत्क्रान्तिदानाम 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 शक्तिरीश त्वया हृता शक्तिरीशत्वया हृता शक्तिरीशत्वया हृता शक्तिरीशत्वया हृता पाशः सलिलराजस्य पाशः सलिलराजस्य पाशः सलिलराजस्य पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे भ्रातुस्तव परिग्रहे भ्रातुस्तव परिग्रहे भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च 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 समस्ता रत्नजातयः समस्ता रत्नजातयः समस्ता रत्नजातयः समस्ता रत्नजातयः वह्निरपि दधौ तुभ्यम् वह्निरपि ददौ तुभ्यं वह्निरपि ददौ तुभ्यं वह्निरपि ददौ तुभ्यम् especially in places where vanhi comes, it should be pronounced as vanhi, just like how we did vanhi. Vanhirapi dadau tubhyam agnisauche च वाससि वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि एवं दैत्येन्द्ररत्नानि एवं दैत्येन्द्ररत्नानि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते समस्तान्याहृतानि ते समस्तान्याहृतानि ते
समस्तान्याहृतानि ते। स्त्रीरत्नमेषा कल्याणी स्त्रीरत्नमेषा कल्याणी, स्त्रीरत्नमेषा कल्याणी, स्त्रीरत्नमेषा कल्याणी। त्वया कस्मान्न गृह्यते। त्वया कस्मान्न गृह्यते, त्वया कस्मान्न गृह्यते, त्वया कस्मान्न गृह्यते। ऋषिरुवाच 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 निशम्येति वचः शुम्भः निशम्येति वचः शुम्भस्, निशम्येति वचः शुम्भस्, निशम्येति वचः शुम्भस्। सददा चण्डमुण्डयोः सतदा चण्डमुण्डयोः, सतदा चण्डमुण्डयोः, सतदा चण्डमुण्डयोः। प्रेषयामास सुग्रीवम् प्रेषयामास सुग्रीवं, प्रेषयामास सुग्रीवं, प्रेषयामास सुग्रीवं। दूतं देव्या महासुरम् दूतं देव्या महासुरं, दूतं देव्या महासुरं, दूतं देव्या महासुरम्। इति चेति च वक्तव्या इति चेति च वक्तव्या, इति चेति च वक्तव्या, इति चेति च वक्तव्या। सा गत्वा वचनान्मम सा गत्वा वचनान्मम, सा गत्वा वचनान्मम, सा गत्वा वचनान्मम। यथा चाभ्येति सम्प्रीत्या यथा चाभ्येति सम्प्रीत्या, यथा चाभ्येति सम्प्रीत्या, यथा चाभ्येति सम्प्रीत्या। तथा कार्यं त्वया लघु तथा कार्यं त्वया लघु, तथा कार्यं त्वया लघु, तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते सतत्र गत्वा यत्रास्ते, सतत्र गत्वा यत्रास्ते, सतत्र गत्वा यत्रास्ते। शैलोदेशेति शोभने शैलोद्देशेति शोभने, शैलोद्देशेति शोभने, शैलोद्देशेति शोभने। तां च देवीं ततः प्राहः तां च देवीं ततः प्राहः। गुरुजी, is it tatah praha or prahash? So there are two ways of saying this. Tam cha devim tataf prahash. If you say that lakshanam maduraya gira, it comes like that. For some people who have difficulties in saying lakshanam, it's a half sh with a l that becomes shlakshanam. But some people have trouble chanting this word. So generally there are two ways. If you are comfortable, shlakshanam is perfect. If you are not, tam cha devim tataf prahash lakshanam. So basically, you're reducing the gap and you're making prahash lakshanam maduraya gira. Still, the sound will come as shlakshanam. Okay, Guruji. So let's do the common way. For some, I've seen this. Many find difficult to chant this word and they chant it incorrectly. So for that, we'll do it like tam cha devim tataf prahash. Tam cha devim tatah prahash, tam cha devim tatah prahash, tam cha devim tatah prahash. Lakshanam maduraya gira. Lakshanam madhuraya gira. I'm sorry, it should not be lakshanam because half sh. So lakshanam maduraya gira. Lakshanam madhuraya gira. Lakshanam madhuraya gira. Lakshanam madhuraya gira. We'll do the full line again. Tam cha devim tataf prahash lakshnam maduraya gira. Tam cha devim tatah prahash lakshanam madhuraya gira. Tam cha devim tatah prahash lakshanam madhuraya gira.
तां च देवीं ततः प्राह श्लक्षणं मधुरया गिरा। दूत उवाच दूत उवाच दूत उवाच दूत उवाच देवि दैत्येश्वरः शुम्भस् देवि दैत्येश्वरः शुम्भस् देवि दैत्येश्वरः शुम्भस् no दे visarga followed by a sha will take the sha sound. So devi daityeshwara shumbhas. देवि दैत्येश्वरः शुम्भस् देवि दैत्येश्वरः शुम्भस् करेक्ट गुरुजी Correct. देवि दैत्येश्वरः शुम्भस् त्रैलोक्ये परमेश्वरः त्रैलोक्ये परमेश्वरः त्रैलोक्ये परमेश्वरः त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन दूतोऽहं प्रेषितस्तेन दूतोऽहं प्रेषितस्तेन दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः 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 तत्सकाशमिहागतः Yeah, here the word should be pronounced as tvat sakasham ihagatah. Tvat sakasham ihagatah. So tvat sakasham ihagatah goes like that. त्वत्सकाशमिहागतः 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 अव्याहताज्ञ सर्वासु अव्याहताज्ञः सर्वासु अव्याहताज्ञः सर्वासु अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु यः सदा देवयोनिषु यः सदा देवयोनिषु यः सदा देवयोनिषु निर्जिताखिल दैत्यारिस् निर्जिताखिलदैत्यारिस् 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 स यदाह शृणुष्व तत् स यदाह शृणुष्व तत् स यदाह शृणुष्व तत् स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलम् मम त्रैलोक्यमखिलं मम त्रैलोक्यमखिलं मम त्रैलोक्यमखिलं मम देवावशानुगाः मम देवावशानुगाः मम देवावशानुगाः मम देवावशानुगाः sometimes in for this line mama trailokyamakilam, that is also a correct way. I think that is probably the better way of saying it. Mama trailokyamakilam mama devavashanugaah. You're holding the im and the ta, trailokya ta and the im, so it will become mama trailokyamakilam. ओके गुरुजी मम मम त्रैलोक्यमखिलं मम देवावशानुगाः मम त्रैलोक्यमखिलं मम देवावशानुगाः मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वान् यज्ञभागानहं सर्वान् यज्ञभागानहं सर्वान् यज्ञभागानहं सर्वान् So since sarvan comes in the middle of a sentence, you don't have to pronounce the na like that for a halant. So yajna bhaganaham sarvan upashnami pratak pratak. ओके गुरुजी यज्ञभागानहं सर्वान् उपास्नामि पृथक् पृथक् यज्ञभागानहं सर्वान् उपास्नामि पृथक् पृथक् यज्ञभागानहं सर्वान् यज्ञभागानहं सर्वान् उपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि त्रैलोक्ये वररत्नानि त्रैलोक्ये वररत्नानि त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः मम वश्यान्यशेषतः मम वश्यान्यशेषतः मम वश्यान्यशेषतः तथैव गजरत्नं च तथैव गजरत्नं च तथैव गजरत्नं च
तथैव गजरत्नं च हृतं देवेन्द्रवाहनम् हृतं देवेन्द्रवाहनं हृतं देवेन्द्रवाहनं हृतं देवेन्द्रवाहनं क्षीरोदमतनोद्भूतम् क्षीरोदमथनोद्भूतं क्षीरोदमथनोद्भूतं क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः अश्वरत्नं ममामरैः अश्वरत्नं ममामरैः अश्वरत्नं ममामरैः उच्छैश्रवसंज्ञं तत् उच्छैश्रवसंज्ञं तत् उच्छैश्रवसंज्ञं तत् उच्छैश्रवसंज्ञं तत् प्रणिपत्यमसमर्पितम् प्रणिपत्य समर्पितं प्रणिपत्य समर्पितं प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु यानि चान्यानि देवेषु यानि चान्यानि देवेषु यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च Guruji, in this book Veshu there is Dirgham Kumudi. गन्धर्वेषु रगेषु च Okay, Guruji. Gandharveshu rageshu cha Gandharveshu rageshu cha Gandharveshu rageshu cha रत्नभूतानि भूतानि Ratnabhutani bhutani Ratnabhutani bhutani Ratnabhutani bhutani तानि मय्येव शोभने तानि मय्येव शोभने तानि मय्येव शोभने तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवि स्त्रीरत्नभूतां त्वां देवि स्त्रीरत्नभूतां त्वां देवि स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयम् लोके मन्यामहे वयम् लोके मन्यामहे वयम् लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ सात्वमस्मानुपागच्छ सात्वमस्मानुपागच्छ अस्मान् उपागच्छ so सा त्वम् अस्मान् उपागच्छ will become सा त्वमस्मानुपागच्छ सात्वमस्मानुपागच्छ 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 यतो रत्नभुजो वयम् यतो रत्नभुजो वयम् यतो रत्नभुजो वयम् यतो रत्नभुजो वयम् मां वा ममानुजं वापि मां वा ममानुजं वापि मां वा ममानुजं वापि मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् निशुम्भमुरुविक्रमं निशुम्भमुरुविक्रमं निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गि भजत्वं चञ्चलापाङ्गि भजत्वं चञ्चलापाङ्गि भजत्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः रत्नभूतासि वै यतः रत्नभूतासि वै यतः रत्नभूतासि वै यतः परमैश्वर्यमतुलम् परमैश्वर्यमतुलं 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 प्राप्स्यसे मत्परिग्रहात् प्राप्स्यसे मत्परिग्रहात् प्राप्स्यसे मत्परिग्रहात् प्राप्स्यसे मत्परिग्रहात् I've heard many people chanting this incorrectly as grihat. It is not grihat. There are two differences. Graha and griha are two different words. Graha is the one that you see navagrahas. Griha is house. Griha pravesham. So that is a different gr. This is a different gra.
So you must be careful. Etad buddhya samalocya. एतद्बुद्ध्या समालोच्य एतद्बुद्ध्या समालोच्य एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज. मत्परिग्रहतां व्रज मत्परिग्रहतां व्रज मत्परिग्रहतां व्रज ऋषिरुवाच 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 इत्युक्त्वा सा तथा देवी इत्युक्ता सा तदा देवी इत्युक्ता सा तदा देवी इत्युक्ता सा सदा तदा देवी इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ. गम्भीरान्तस्मिता जगौ गम्भीरान्तस्मिता जगौ गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा दुर्गा भगवती भद्रा दुर्गा भगवती भद्रा दुर्गा भगवती भद्रा ययेधं धार्यते जगत्. ययेदं धार्यते जगत् ययेदं धार्यते जगत् ययेदं धार्यते जगत् देव्युवाच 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 sorry, सत्यमुक्तं त्वया नात्र. Guruji, I wrote it down natram. Where is it? Satyamuktam tvaya natram. Natra, Guruji. सत्यमुक्तं त्वया नात्रम् इत्याह. Oh, okay. सत्यमुक्तं त्वया नात्रम्. सत्यमुक्तं त्वया नात्रम् सत्यमुक्तं त्वया नात्रम् सत्यमुक्तं त्वया नात्रम् इत्याकिञ्चित् त्वयोधितम्. इत्याकिञ्चित् त्वयोदितम् इत्याकिञ्चित् त्वयोदितम् इत्याकिञ्चित् त्वयोदितम् No, can we do it as satyamuktam tvaya natra mityakinchit tvayoditam? Okay, Guruji. Hmm. I will cross it off. Yeah. सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम्. Is that correct, Guruji? Correct. सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम्. सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम्. त्रैलोक्याधिपतिः शुम्भो. त्रैलोक्याधिपतिः शुम्भो त्रैलोक्याधिपतिः शुम्भो त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः. निशुम्भश्चापि तादृशः निशुम्भश्चापि तादृशः निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातम्. किं त्वत्र यत्प्रतिज्ञातम् किं त्वत्र यत्प्रतिज्ञातम् किं त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम्. मिथ्या तत्क्रियते कथम् मिथ्या तत्क्रियते कथम् मिथ्या तत्क्रियते कथम् श्रूयताम् अल्पबुद्धित्वात्. श्रूयतामल्पबुद्धित्वात् श्रूयताम् अल्पबुद्धित्वात् श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा. प्रतिज्ञाया कृता पुरा प्रतिज्ञाया कृता पुरा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे. यो मां जयति संग्रामे यो मां जयति संग्रामे यो मां जयति संग्रामे यो मे दर्पं व्यपोहति. यो मे दर्पं व्यपोहति यो मे दर्पं व्यपोहति यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके. यो मे प्रतिबलो लोके यो मे प्रतिबलो लोके यो मे प्रतिबलो लोके स मे भर्ता भविष्यति.
समे भर्ता भविष्यति समे भर्ता भविष्यति समे भर्ता भविष्यति तथा गच्छतु शुम्भोऽत्र तदा गच्छतु शुम्भोऽत्र तदा गच्छतु शुम्भोऽत्र तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः निशुम्भो वा महाबलः निशुम्भो वा महाबलः निशुम्भो वा महाबलः मां जित्वा किं चिरेणात्र मां जित्वा किं चिरेणात्र मां जित्वा किं चिरेणात्र मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु पाणिं गृह्णातु मे लघु पाणिं गृह्णातु मे लघु प्रा सारी गुरुजी पाणिं गृह्णातु मे लघु पाणिं गृह्णातु मे लघु पाणिं गृह्णातु मे लघु पाणिं गृह्णातु मे लघु दूत उवाच दूत उवाच दूत उवाच दूत उवाच अवलिप्तासि मैवं त्वम् अवलिप्तासि मैवं त्वम् अवलिप्तासि मैवं त्वम् अवलिप्तासि मैवं त्वम् देवि ब्रूहि ममाग्रतः देवि ब्रूहि ममाग्रतः देवि ब्रूहि ममाग्रतः देवि ब्रूहि ममाग्रतः त्रैलोक्ये खपुमांस्तिष्ठे त्रैलोक्ये कः पुमांस्तिष्ठे त्रैलोक्ये कः पुमांस्तिष्ठे त्रैलोक्ये कः पुमांस्तिष्ठे करेक्ट अग्रे शुम्भनिशुम्भयोः अग्रे शुम्भनिशुम्भयोः अग्रे शुम्भनिशुम्भयोः अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् अन्येषामपि दैत्यानाम् अन्येषामपि दैत्यानाम् अन्येषामपि दैत्यानाम् सर्वे देवानवैयुधि सर्वे देवानवैयुधि सर्वे देवानवैयुधि सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि तिष्ठन्ति सम्मुखे देवि तिष्ठन्ति सम्मुखे देवि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका किं पुनः स्त्री त्वमेकिका किं पुनः स्त्री त्वमेकिका किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास् इन्द्राद्याः सकला देवास् इन्द्राद्याः सकला देवास् इन्द्राद्याः सकला देवास् तस्तुर्येषां न संयुगे तस्तुर्येषां न संयुगे तस्तुर्येषां न संयुगे तस्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां शुम्भादीनां कथं तेषां शुम्भादीनां कथं तेषां शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् स्त्रीप्रयास्यसि सम्मुखं स्त्रीप्रयास्यसि सम्मुखं स्त्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता सा त्वं गच्छ मयैवोक्ता सा त्वं गच्छ मयैवोक्ता सा त्वं गच्छ मयैवोक्ता इट्स जस्ट गच्छ सा त्वं गच्छ गच्छ दैट्स ऑल ओके गुरुजी सा त्वं गच्छ राइट गच्छ गच्छ हाँ सा त्वं गच्छ मयैवोक्ता सा त्वं गच्छ मयैवोक्ता सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः पार्श्वं शुम्भनिशुम्भयोः पार्श्वं शुम्भनिशुम्भयोः पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूत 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 केशाकर्षणनिर्धूत
गौरवामागमिष्यसि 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 देव्युवाच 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 एवमेतद्बली शुम्भो एवमेतद्बली शुम्भो एवमेतद्बली शुम्भो एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः निशुम्भश्चापि तादृशः निशुम्भश्चापि तादृशः निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञा मे किं करोमि प्रतिज्ञा मे किं करोमि प्रतिज्ञा मे किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा यदनालोचिता पुरा यदनालोचिता पुरा यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते सत्वं गच्छ मयोक्तं ते सत्वं गच्छ मयोक्तं ते सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः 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 तदा चक्ष्वासुरेन्द्राय तदा चक्ष्वासुरेन्द्राय तदा चक्ष्वासुरेन्द्राय तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् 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 ॐ श्रीजगदम्बार्पणमस्तु ॐ श्री जगदम्बार्पणमस्तु. Thank you, Guruji. Thank you so much.